अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य श्रीकृष्ण ऋषिः श्रीसूर्यात्मा त्रिभुवनेश्वरो देवता अनुष्टुप्छन्दः हरितः यरथं दिवाकरं घृणिरिति बीजम् ॐ नमो भगवते जितवैश्वानरजातवेदस इति शक्तिः ॐ नमो भगवते आदित्याय नम इति कीलकम् ॐ अग्निगर्भदेवता इति मन्त्रः ॐ नमो भगवते तुभ्यमादित्याय नमो नमः श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् भास्वद्रत्नाढ्यमौलिस्फुरधरधररुचारञ्जितश्चारुकेशः भास्वन्यो दिव्यतेजः करकमलयुतस्वर्णवर्णप्रभाभिः विश्वाकाशावकाशग्रहवति शिखरे भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिः।